भवति यदनुभावात् एडमूकोपि वाग्मी जडमतिरपि जन्तुः जायते प्राज्ञमौलिः सकलवचनचेतो देवता भारती सा मम वचसि निधत्तां सन्निधिं मानसे च। अत्र विवक्षितः विषयः शाब्दबोधः। बोधो नाम ज्ञानम्। ज्ञानं वृत्तिविशेषः, यद्वा आत्मनः गुणः अथवा मनसः वृत्तिविशेषः। आत्मगुणत्वेन ज्ञानं स्वीकृतं नैयायिकैः, आत्मस्वरूपत्वेन स्वीकृतं वेदान्तिभिः। साङ्ख्यास्तु मनोवृत्तित्वेन ज्ञानं मन्यन्ते। अस्तु ज्ञानस्य स्वरूपं यत्किञ्चित्, परन्तु बोधस्तु ज्ञानञ्च अस्माकम् अनुभवसिद्धो विषयः। सर्वैरपि बोधः अनुभूयते। अहमिदानीं बुद्धः, अहमिदानीं ज्ञातवान्, अहं जानामि। अहं जानामि इत्यत्र केन कारणेन, केन साधनेन, केन वा प्रमाणेन जानामि इत्यपि जानामि। इदानीं प्रत्यक्षतः इन्द्रियेभ्यः अर्थानां यदा ग्रहणं जायते तदानीं प्रत्यक्षेण गृह्णामि इति मम अनुभवः। इदं मे ज्ञानं यदुत्पन्नं तज्ज्ञानं प्रत्यक्षरूपम् इन्द्रियेभ्यः जातम्, इन्द्रियाणि कृतकारणानि इति मम अनुभवः अस्ति। एवमेव आनुमानिकं ज्ञानं यदा उत्पन्नं दूरात् आकाशे शब्दं श्रुतवतः पुरुषस्य, गृहे वर्तमानस्य, आकाशे विमानं चलति इति यज्ज्ञानं विमानस्य अदर्शनेपि जायते। एतत्तु विमानस्य प्रत्यक्षात्मकं ज्ञानं नास्ति। विमानम् इन्द्रियेभ्यः विमानस्य सम्बन्धो न जातः। एवम् इन्द्रियसन्निकर्षाभावेपि उत्पद्यमानं यज्ज्ञानं तच्च शब्देन अनुमितं ज्ञानं। तस्मात् इदं ज्ञानम् अनुमानात्मकम्, अनुमित्यात्मकम्, आनुमानिकं ज्ञानम् इत्युच्यते। तृतीयञ्च ज्ञानं यदा च न किञ्चिदपि इन्द्रियसंप्रयोगः, इन्द्रियसंप्रयोगाः नास्ति, हेतुरपि नास्ति, व्याप्तिबलान् निश्चेतुं हेतुरपि नास्ति, इन्द्रियसंप्रयोगोपि नास्ति। शब्दश्रवणेन, वाक्यश्रवणेन मनसि उत्पद्यमानं ज्ञानं किञ्चिदस्ति। तत्तु शाब्दयामि इति अस्माकम् अनुभवोऽस्ति। अहं शब्देन इदं ज्ञानं प्राप्तवान् इति यः अनुभवः, तस्य अनुभवस्य विषयीभूतं यज्ज्ञानं तत् शाब्दबोधः इत्युच्यते। अस्माकं यत् आन्तरिकः अनुभवः अस्ति स च अनुव्यवसायः इत्युच्यते। व्यवसायो नाम ज्ञानम्, अनुव्यवसायो नाम पश्चाज्जायमानं ज्ञानं, ज्ञानविषयकं ज्ञानं यज्जायते तज्ज्ञानम् अनुव्यवसायः। प्रत्यक्षेण किञ्चित् ज्ञानं जातम्, इदं मे प्रत्यक्षं जातम्, इयं घटी इति प्रत्यक्षं जातम्। एतत् प्रत्यक्षस्य उत्पत्त्यनन्तरं मम मनसि मम इदानीं घटी प्रत्यक्षम् अनु जातम् इति यज्ञायते, यज्जायते ज्ञानं तज्ज्ञानम्। अहं घटं घटीं पश्यामि इति यज्ञानं, ज्ञानस्य ज्ञानं, तच्च ज्ञानम् अनुव्यवसायः इत्युच्यते। एवञ्च अनुव्यवसायेन किं किं दृश्यते, अहमिति जानामि। अनुव्यवसायज्ञाने कः विषयः, अहमित्यपि विषयः, अहं जानामि इत्यस्ति खलु, अहमपि विषयः, जानामि इति ज्ञानं विषयः, कदाचित् न जानामि तदपि विषयः, कदाचित् जानामि इति विषयः, कदाचित् न जानामि इति अज्ञानमपि विषयः, ज्ञानमपि विषयः, ज्ञानस्य विषयः अपि विषयः। यतः किं जानामि, अहं घटं जानामि, तर्हि घटस्य घटोपि विषयः, केन साधनेन जानामि सोपि विषयः, प्रत्यक्षेण जानामि, शब्देन जानामि, अनुमानेन जानामि सोपि विषयः। एवञ्च अहं शाब्दयामि इति प्रत्यक्षेण, प्रत्यक्षम् अनुव्यवसायेन, मानसप्रत्यक्षेण,
शाब्दबोधः सर्वेषां भवति इति इति तु प्रमेयं सर्वैः अङ्गीकृतम्। तस्मात् शाब्दबोधः निराकर्तुं नैव शक्यते। शब्दः अपि एकं प्रमाणं, शब्देन साधनेन अस्माभिः ज्ञानं जायते, तेन ज्ञानेन मया किञ्चित् अधीतम् इति यज्ज्ञानमस्ति तत्तु शाब्दबोधात्मकं ज्ञानम्। वस्तुतः आनुमानिकं ज्ञानं क्वचिदेव जायते, प्रत्यक्षं शाब्दबोधश्चेत्यधिकम्। गृहे एकस्य मनसि उत्पन्नाः ये भावाः तान् अन्यस्मै सूचयितुं वयं शब्दान् प्रयुञ्ज्महे, शब्दद्वारा अस्माभिः विचारविनिमयः क्रियते। तदानीं शब्दम् उपयुज्य क्रियते, विचाराः कथं गृहीताः? शब्देन गृहीताः, न तु अनुमानेन न वा प्रत्यक्षेण। एवञ्च शाब्दबोधः अस्माकम् अनुभवसिद्धः विषयः। अत एव शास्त्रकारैः फलानि गृहीत्वा तेषां फलानां किं कारणमिति स्वीकृतम्। प्रत्यक्षं जायते, प्रत्यक्षस्य कारणं किम्? इन्द्रियाणि। आनुमानिकं ज्ञानं जायते अनुमित्यात्मकं, तस्य कारणानि कानि? हेतुः, व्याप्तिश्च। एवं शाब्दबोधात्मकं ज्ञानम् अनुभवसिद्धं, तस्य ज्ञानस्य कारणं किं? शब्दः। एवं शब्देन किञ्चित् ज्ञानं जायते, स च शाब्दबोधः इत्युच्यते। बोधः ज्ञानं, शब्दस्य अयं शाब्दः शब्दसम्बन्धी इत्यर्थः। शब्दसम्बन्धी बोधः शाब्दबोधः। शाब्दबोधो नाम श्रोतृजन्यं ज्ञानं नास्ति। श्रोत्रेण श्रवणेन्द्रियेण गृह्यमाणः विषयः कः? केवलं शब्दः। तत्तु प्रत्यक्षम्। इन्द्रियजन्यं यज्ज्ञानं भवति तच्च प्रत्यक्षं, श्रावणप्रत्यक्षम् इत्युच्यते। यथा चाक्षुप्रत्यक्षं, रासनप्रत्यक्षं, तथा श्रोत्रेणापि किञ्चित् प्रत्यक्षं जायते। तस्य प्रत्यक्षस्य विषयः कः? शब्दः, ध्वनिमात्रं, न तु अर्थः। शाब्दबोधः इति यज्जायते, शाब्दबोधस्य विषयः न तु शब्दः, अपि तु शब्दः तत्र कारणं। शब्दे श्रवणेन्द्रियेण शब्दे गृहीते, शब्दश्रवणानन्तरं शब्दविश्लेषणपूर्वकं यदर्थज्ञानं जायते, तज्ज्ञानं शाब्दबोधः। अवगतं वा? एवञ्च श्रावणप्रत्यक्षं भिन्नं। श्रावणप्रत्यक्षानन्तरं वाक्यं वाक्यश्रवणात् परम् इत्यर्थः। तत् वाक्यश्रवणं कथं भवति? प्रत्यक्षेण जायते। तस्मात् प्रत्यक्षात्मकं श्रावणं ज्ञानम् इदानीं भवतां जायमानमस्ति। मया कण्ठेन शब्दाः उत्पादिताः, ते च शब्दाः भवतां श्रोतृपथं गताः। श्रवणेन्द्रिये सन्निकृष्टास्सन्तः शब्दाः गृहीताः भवद्भिः। तत्तु केवलं वाक्यज्ञानं, केवलं पदज्ञानं, श्रावणात्मकं ज्ञानं तत्। तत्तु प्रत्यक्षात्मकं, परन्तु तदनन्तरं मनसि वाक्यस्य विश्लेषणं क्रियते। तस्य वाक्यस्य प्रत्येकं पदस्य अर्थः कः, अर्थस्य सम्बन्धः कः इति विचारपूर्वकं यत् मया उक्तः अर्थः यः गृहीतः भवद्भिः, न तु शब्दः, शब्दादर्थो यः गृहीतः, अर्थज्ञानं शाब्दबोधः इत्युच्यते। एवञ्च शाब्दबोधस्य विषयः न तु शब्दः, अपि तु अर्थः। एवञ्च शाब्दबोधो नाम शब्दात् जायमानः बोधः, अर्थबोधः शाब्दबोधः। शब्दात् जायमानः अर्थस्य बोधः शाब्दबोधः, शब्दार्थस्य बोधः, वाक्यार्थस्य बोधः। अत्र इदानीं किञ्चित् विमर्शामः। शाब्दबोधस्य कारणं किम् इत्युक्तं? शब्दः इत्युक्तं। प्रथमं प्रक्रियां, शाब्दबोधः कथम् उत्पद्यते इति प्रक्रियां विचारयामः। तदनु शाब्दबोधस्य आकारः कः, शाब्दबोधस्य विषयः कः, शाब्दबोधस्य विषयः केन ज्ञायते इति विचारः। इदानीं प्रक्रियाविचारः, शाब्दबोधः कथं जायते। यथा च प्रत्यक्षं जायते तथैव शाब्दबोधोऽपि जायते। प्रत्यक्षं कथं जायते? प्रथमं इन्द्रियसन्निकर्षः, सन्निकृष्टं वस्तु भवेत्, इन्द्रियसन्निकर्षः भवेत्, इन्द्रियं करणं, सन्निकर्षः तत्र मध्ये
व्यापारः तदनन्तरं तेन सन्निकर्षात् परं अर्थप्रत्यक्षं जायते तत्प्रत्यक्षं मनसि जायते एवञ्च तच्च प्रत्यक्षं फलरूपम् एवञ्च किञ्चित् फलं तस्य करणं करणं किञ्चित् भवति तस्य किञ्चित् व्यापारः भवति एवञ्च व्यापारेण सहितं कारणं करणं भवति तच्च इन्द्रियम् एवञ्च अर्थेन्द्रिय अर्थसन्निकृष्टमिन्द्रियं प्रत्यक्षं जनयति अर्थसन्निकृष्टमिन्द्रियं प्रत्यक्षं जनयति इति प्रत्यक्षं जायते एवमेव शाब्दबोधे एकं करणं भवेत् एकः व्यापारः एकं फलं भवेत् फलं किं शाब्दबोधः फलं उत्पद्यमानः बोधः फलं जायते केन जायते शब्देन जायते तस्मात् शब्दः करणं व्यापारः कः तत्र इन्द्रियार्थसन्निकर्षः नास्ति तत्र शब्दः व्यापारः खलु इन्द्रियार्थसन्निकर्षसम्बन्धः नास्ति अत्र शब्दस्य अर्थेन सह सन्निकर्षः शब्दस्य अर्थेन यथा इन्द्रियस्य अर्थेन सह सन्निकर्षः करणस्य अर्थेन सह सन्निकर्षः अत्रापि शब्दस्य अर्थेन सह सन्निकर्षः अपेक्षितः शब्दस्य अर्थेन सह कस्सन्निकर्षः वर्तते इति चेत् सम्बन्धः शब्दार्थयोः सम्बन्धः वृत्तिः इत्युच्यते शब्दस्य अर्थस्य च मध्ये यः सम्बन्धः भवति स च सम्बन्धः वृत्तिशब्देन उच्यते अयं शब्दः अस्मिन्नर्थे वर्तते अयं शब्दः शब्दः अस्मिन्नर्थे अनेन सम्बन्धेन वर्तते इति वृत्तिः सम्बन्धः शब्दः अर्थे अस्ति खलु अर्थशब्देन भवति परन्तु शब्दः अर्थे भवति अस्मिन्नर्थे अयं शब्दः मया प्रयुक्तः इति व्यवहारः अस्मिन्नर्थे अयं शब्दः मया प्रयुक्तः इति व्यवहारः एवं खलु घटे अर्थे घटशब्दः प्रयुक्तः गङ्गातीरे अर्थे गङ्गाशब्दः प्रयुक्तः तीरे अर्थे एवञ्च अर्थे शब्दः वर्तते तस्मात् स च सम्बन्धः केन सम्बन्धेन वर्तते येन सम्बन्धेन वर्तते स च सम्बन्धः वृत्तिशब्देन उच्यते शब्दस्य अर्थे वर्तनं केन सम्बन्धेन संयोगः भवति वा शब्दः अर्थे संयुज्यते वा अथवा शब्दस्य अर्थस्य समायो वर्तते वा शब्दार्थयोर्मध्ये किं तादात्म्यमस्ति किं शब्दार्थयोर्मध्ये अभेदः अर्थेव शब्दः शब्दे एव अर्थो वा नास्ति अर्थस्तु लोके अस्ति शब्दस्तु ध्वनिविशेषः आकाशे वर्तते आकाशस्य गुणः शब्दः आकाशस्य गुणः अर्थस्तु लोके वर्तते तादात्म्यं नास्ति अभेदो नास्ति अर्थशब्दयोः कः सम्बन्धः न समवायः गुणगुणिनोस्समवायः सम्बन्ध संयोगसम्बन्धः आकाशगुणः शब्दस्तु आकाशगुणः गुणस्य द्रव्येण सह संयोगसम्बन्धो न भवति तस्मात् कोऽपि सम्बन्धः नास्ति स च सम्बन्धः विलक्षणसम्बन्धः वृत्तिशब्देन उच्यते मीमांसकैः स च सम्बन्धः स्वाभाविकः कश्चित् सम्बन्धविशेषः अस्ति इति स्वीकृतं मीमांसकैः शब्दार्थयोर्मध्ये औत्पत्तिकस्तु शब्देन अर्थस्य सम्बन्धः औत्पत्तिकः यथा च शब्दः शब्दस्वभावतः शब्दस्य स्वभावे एव अर्थमनति अर्थं विहाय शब्दः एव न भवति तस्मात् अर्थबोधकत्वस्वभावः यः शब्दे अस्ति अर्थबोधकत्वशक्तिः सैव शक्तिः तत्र मीमांसकैः स्वाभाविकी शक्तिः काचित् शब्दे अस्ति इति सा शक्तिरेव शब्दार्थयोर्मध्ये सम्बन्धः अर्थबोधनशक्तिः अर्थबोधकताशक्तिः या शब्दे अस्ति यथा अङ्कुरजननशक्तिः बीजे अस्ति अङ्कुरस्य बीजस्य च मध्ये कः सम्बन्धः इति पृष्टे अङ्कुरजननशक्तिः बीजे अस्ति खलु सा शक्तिरेव सम्बन्धः अङ्कुरस्य तयोर्मध्ये सम्बन्धः जनकताशक्तिरेव सम्बन्धः एवं शब्दस्य अर्थबोधजनकतासम्बन्धः यः अस्ति स एव सा शक्तिरस्ति सा शक्तिरेव शब्दार्थयोर्मध्ये सम्बन्धः इति मीमांसकानां मतं स्वाभाविकः सम्बन्धः एषः यथा शब्दः उत्पन्नः तथा सहजत एव स्वाभाविकी काचित् शक्तिरस्ति तस्मिन् तस्मात् शब्दार्थयोस्सम्बन्धः नित्यः तैरङ्गीक्रियते नित्यः कश्चित् सम्बन्धः तैरङ्गीक्रियते मीमांसकैः प्रश्नः चेत् अनन्तरं स्वीकरिष्यामि अतः प्रश्नान् भवन्तः लिखित्वा स्थापयन्तु
तदनन्तरं विचारार्थं स्वीकरिष्यामः. नैयायिकानां मते तावत् स्वाभाविकसम्बन्धः नाङ्गीक्रियते. वस्तुतः नैयायिकानां मते शक्तिरेव नाङ्गीक्रियते. शक्तिः इति कश्चित् पदार्थे एव नास्ति. स्वाभाविकी शक्तिः इति पदार्थेषु कुत्रापि नास्ति. तस्मात् शक्तिरूपपदार्थाभावात् अतः अतीन्द्रियत्वात् नैयायिकैः अतीन्द्रियाणि प्रमाणं विना नाङ्गीक्रियन्ते. तस्मात् नैयायिकाः शक्तिपदार्थं नाङ्गीकुर्वन्ति इत्यतः स्वाभाविकीं शक्तिं वा शक्तिविशेषं वा सम्बन्धं वा स्वाभाविकत्वं वा नित्यत्वं वा नाङ्गीकुर्वन्ति शब्दार्थयोः. तर्हि अन्येव सम्बन्धः इति निरूपणीयः. स च सम्बन्धः ईश्वरेच्छा एव सम्बन्धः, सङ्केतस्सम्बन्धः इति कथयन्ति. सङ्केतस्सम्बन्धः शब्दार्थयोर्मध्ये सङ्केतः आधुनिकैः अवगन्तव्यं चेत् मया एकेन शब्दः कन्वेन्शन् इत्युच्यते खलु. कन्वेन्शन् इति शब्दः, दिस् वर्ड् कन्वेस् दिस् मीनिङ्ग्. कन्वेन्शन् इति यदस्ति तत् सङ्केतः इति सङ्केतशब्देन उच्यते. सङ्केतो नाम ईश्वरेच्छा, इच्छाविशेषः. अयं शब्दः अमुम् अर्थं बोधयतु इति इच्छया केनचित् एकवारम् इच्छा कृता, तदनन्तरं सर्वैः सा इच्छा अनुसृता. तयोर्मध्ये इच्छा एव सम्बन्धः, इच्छा एव सम्बन्धः. यथा अहं नूतनं वस्तु उत्पाद्य, नूतनं वस्तु मया निर्मितं, निर्माणात् परं यः निर्माति निर्मापकः, जनाः पृच्छन्ति अस्य नाम किम्, अयं तु नूतनः पदार्थः अस्य नाम किम्, एपल् इत्युक्तवान् कश्चित्. तर्हि तदनन्तरं सर्वे एपल् इति स्वीकृतवन्तः. एपल् इति तस्य इच्छा मात्रम्, इच्छया तेन उक्तं यस्य अस्य शब्दस्य अस्य अर्थस्य अयम् अर्थः अयं शब्दः इति इच्छा मात्रं तेन सूचितम्. एवञ्च इच्छा एव सम्बन्धः. यथा आधुनिकानाम् इच्छा शब्दार्थयोर्मध्ये सम्बन्धः भवति, तथैव पाणिनिनापि सूचितं. पाणिनिनापि किमुक्तं, वृद्धिरादैच् आदैचित्तनयोः आदैच् इत्येतेषां वर्णानां वृद्धिः इति संज्ञा, इति संज्ञा इति तेन तस्य इच्छा कृता, तेन इच्छा कृता, तस्मात् वृद्धिसंज्ञा. वृद्धिरिति व्यवहारः पाणिनीये, वृद्धिरिति व्यवहारः केषां वर्णानाम्, आदेच् वर्णानाम्, अदेयं गुणः. एवं खलु. एवञ्च पाणिनिना याः संज्ञाः कृताः, संज्ञानाम् अर्थस्य च मध्ये कः सम्बन्धः, इच्छासम्बन्धः. एकादशे हनि पिता नाम कुर्यादिति पिता नाम करोति स्वपुत्रस्य, कः सम्बन्धः, तस्य नाम्नः तस्य पुत्रस्य च सम्बन्धः कः, इच्छा मात्रं, पितुः इच्छा मात्रं. तस्मात् इच्छैव पदपदार्थयोर्मध्ये सम्बन्धं घटयति. तस्मात् इच्छा एव सम्बन्धः इति नैयायिकानां मतं. सङ्केतशब्देन ते कथयन्ति. एवञ्च वृत्तिः सङ्केतरूपिणी भवति अथवा लक्षणारूपिणी भवति. कदाचित् लक्षणाविषये अनन्तरं चिन्तयामः. लक्षणा नाम कदाचित् सङ्केतितस्य अर्थस्य सम्बन्धं यत् प्राप्नोति तत् सा सम्बन्धः लक्षणा. यथा च कदाचित् अस्माभिः गङ्गां प्रविशति इत्यस्य कोऽर्थः, गङ्गां प्रविशति, गङ्गाप्रवाहं प्रविशति इत्यर्थः, जलं प्रविशति इत्यर्थः. गङ्गायां नौः इत्युक्ते कः अर्थः, गङ्गायामेव अस्ति इत्यर्थः, प्रवाहे नौः इत्यर्थः. परन्तु गङ्गायां तस्य गृहम् इत्युक्ते गङ्गातीरे इत्यर्थः. किमर्थं गङ्गातीरे, प्रवाहे तु गृहं न भवति, तस्मात् प्रवाहसमीपे इत्यर्थः. एवञ्च यत्र मुख्यार्थः न सम्भवति तत्र मुख्यार्थसम्बद्धमर्थं वयं स्वीकरिष्यामः. मुख्यार्थबाधे सति, मुख्यार्थे कदाचित् यदा बाधो जायते बाधे सति मुख्यार्थसम्बद्धमर्थं कञ्चित् वयं स्वीकुर्मः. एष पारम्परिकसम्बन्धः लक्षणा इत्युच्यते. साक्षात् इच्छा यत्र वर्तते तस्य सम्बन्धः मुख्यार्थः, यत्र मुख्यार्थः बाधितः पारम्परिकसम्बन्धः स्वीकृतः तत्र लक्षणा इत्युच्यते. एवञ्च एतत् सरलभाषया मया उक्तं, पारिभाषिक लक्षणानि मया न स्वीकृतानि अत्र. शक्यसम्बन्धो लक्षणा इति शक्यसम्बन्धो लक्षणा इति लक्षणायाः लक्षणम्. एवञ्च एतद्वयं शक्तिः लक्षणा चेति द्वयं वृत्तिः, वृत्त्या शब्दस्य अर्थेन सम्बन्धः.
व्यञ्जनापि तृतीयः प्रकारकः कश्चित् सम्बन्धो सम्बन्धोऽस्ति इति आलङ्कारिकः व्यञ्जनाप्यस्ति कदाचित् शब्देन अर्थो व्यज्यते शब्देन अर्थः नोच्यते न वा लक्ष्यते अपि तु व्यज्यते अवगतं खलु एवं खलु गङ्गायां घोष इति मुख्यार्थः न स्वीक्रियते मुख्यार्थो न स्वीक्रियते बाधात् गङ्गातीरे इति तु लाक्षणिकोऽर्थः परन्तु गृहमत्यन्तं पावनमिति तु व्यज्यते गृहमत्यन्तं पावनम् इति तु नोक्तं न वा लक्षितम् अपि तु व्यक्तं व्यञ्जितं तस्मात् व्यञ्जनावृत्त्या व्यञ्जनापि काचित् वृत्तिः तृतीया वृत्तिरस्ति इति आलङ्कारिकः व्यञ्जनालक्षणायाम् अन्तर्गच्छति इति अन्ये एवञ्च तत्र वृत्तिविभागे वृत्तवृत्तीनां स्वस्वरूपे वृत्तीनां लक्षणे च तत्र मतिभेदास्सन्ति शास्त्रकारेषु तथापि वृत्तिस्सर्वे स्वीकृता शब्दस्वीकृतः शब्दस्य अर्थेन सह सम्बन्धः स्वीकृतः शब्दस्य अर्थेन सह सम्बन्धकारणतः यदा पदार्थस्य उपस्थितिर्जायते पदार्थोपस्थितिरेव व्यापारः तेन व्यापारेण शाब्दबोधो जायते इदानीं किं जातं शब्दश्रुतः शब्दश्रवणानन्तरं सम्बन्धद्वारा अर्थस्य स्मरणं जायते सम्बन्धद्वारा अर्थस्य स्मरणं जायते स्मृते स्मृतानाम् अर्थानां पारस्परिकसम्बन्धः ज्ञायते तदानीं च वाक्यार्थः ज्ञातः तदानीं शाब्दबोधः निष्पन्नः उदाहरणं किञ्चित् एकं वाक्यं स्वीक्रियतां सामान्यतः अस्माकं शाब्दबोधकक्षासु रामः वनं गतः इति स्वीक्रियते जनाः मां सर्वदा पृच्छन्ति रामं सर्वदा वनं किमर्थं प्रेषयन्ति कदाचित् अयोध्यामपि प्रेषयन्तु एवं बालः मधुरं खादति सम्यगस्ति वाक्यं बालः मधुरं खादति एवञ्च बालः कर्ता मधुरं खादति अत्र शाब्दबोधो जातः शब्दः कः अत्र कः शब्दः एकैकं पदं वाक्यमपि शब्दः समग्रं वाक्यम् एकैकं पदमपि शब्दः तस्य शब्दस्य एकैकस्य पदस्य अर्थः कः वयं जानीमः बालः इत्यस्य कश्चिदर्थोऽस्ति मधुरम् इत्यस्य कश्चिदर्थोऽस्ति खादति इत्यस्य कश्चिदर्थोऽस्ति तेषाम् अर्थानां मध्ये परस्परसम्बन्धः कर्तृकर्मभावसम्बन्धाः अस्माभिः ज्ञाताः तदनन्तरम् ओहो बालकर्तृक मधुरकर्मकं खादनं वर्तमानकालिकं खादनम् अत्र बोधितम् इति यज्ज्ञानं जायते तज्ज्ञानं शाब्दबोधः तज्ज्ञानं शाब्दबोधः इदम् अन्वयज्ञानं पदार्थानां ज्ञानमात्रं न अपि तु पदार्थानाम् अन्वयज्ञानं पदार्थानां पारस्परिकसम्बन्धज्ञानं यद्वर्तते तज्ज्ञानं शाब्दबोधः न केवलम् अर्थज्ञानमिदम् अर्थास्तु पूर्वमेव ज्ञाताः अर्थाः पूर्वमेव गृहीतः अर्थज्ञानाभावे इदं पदम् अमुमर्थं बोधयति इति कथं ज्ञायते सम्बन्धज्ञानार्थं सम्बन्धिज्ञानं पूर्वमेव अपेक्षितं बालः पूर्वमेव ज्ञातः यदि बालो न ज्ञातः तर्हि जनाः वाक्यं श्रुतवतः अहम् इदं पदं न जानामि अस्य पदस्य अर्थं न जानामि इति कथयति सः तस्मात् वाक्यार्थो न ज्ञातः चैनाभाषायाः अहम् अत्र वाक्यं यदि कथयामि तर्हि भवतां मनसि कस्यापदस्य कोऽपि अर्थः इति न ज्ञातः किमर्थं न ज्ञातं सः अर्थः ज्ञातः परन्तु अस्य पदस्य अयमर्थः इति सम्बन्धज्ञानं नास्ति क्वचित् अर्थज्ञानं नास्ति क्वचित् पदज्ञानं नास्ति क्वचित् पदपदार्थयोर्मध्ये सम्बन्धज्ञानं नास्ति पदपदार्थयोः सम्बन्धज्ञानं तदैव भवति यदा च पदज्ञानं जातं पदार्थज्ञानं पूर्वमेव अस्ति पूर्वमेव पदपदार्थयोः सम्बन्धः केनचित् बोधितश्चेत् सो यूनिटि डिक्षनरि कोशः अपेक्षितः अथवा कस्यचित् पुरुषस्य बोधनमपेक्षितम् अस्य शब्दस्य अयमर्थः इति अत एव कक्षायाम् अध्यापकः अस्य पदस्य अयमर्थः इति कथयति तदानीं वाक्यार्थज्ञानं स्वयं जायते तस्मात् वाक्यार्थज्ञानार्थं पदार्थज्ञानं प्रथमपेक्षितं पदार्थज्ञानञ्च पदपदार्थसम्बन्धज्ञानेन जायते पदपदार्थसम्बन्धज्ञानं पूर्वमेव गृहीतम् इदानीं स्मृतं तस्य स्मरणे पदज्ञानेन पदार्थसम्बन्धज्ञानं स्मृतं
पदार्थसम्बन्धः स्मृतः, स्मृतश्च पदार्थसम्बन्धः, तेन सम्बन्धेन पदार्थस्मरणं जातम्। इदानीं पदार्थदर्शनं नास्ति, पदार्थस्य स्मरणं जातं मनसि। पदार्थस्मृतौ सत्यां, स्मृतानां पदार्थानां मध्ये सम्बन्धः इदानीं कृतः अस्माभिः। ओहो, अयं कर्ता, इयं क्रिया, अस्यां क्रियायाम् इदं कर्म इति यः सम्बन्धः अस्माभिः योजितः, स च वाक्यार्थः इत्युच्यते। पदार्थः भिन्नः, वाक्यार्थः भिन्नः। पदार्थः पदेन बोध्यते, पदेन स्मार्यते, न तु बोध्यते। पदेन अर्थः स्मार्यते, पदेन अर्थस्य स्मरणं जायते, तदनन्तरं वाक्यार्थज्ञानम् अनुभूयते। यतः पूर्वं वाक्यार्थः केनापि न ज्ञातः, पूर्वम् अज्ञातस्य वाक्यार्थस्य ग्रहणं यज्जायते, स च अनुभवः न तु स्मरणम्। अत एव नूतनानि नूतनानि वाक्यानि सृजामहे, तैः नूतनैः नूतनैः वाक्यैः नूतनाः नूतनाः अर्थाः वाक्यार्थाः अस्माभिः गृह्यन्ते। अत एव खलु आनन्दः जायते, आनन्दः सर्वदा स्मरणेन न भवति, अपि तु अनुभवेन जायते। तस्मात् काव्यार्थानुभवः किमर्थम् आनन्दं जनयति इत्युक्ते सः अपूर्वः। काव्यवाक्येन वाक्यार्थज्ञानं यज्ज, स च वाक्यार्थः अपूर्वः सः, तस्मादेव आनन्दः जायते। सः विलक्षणः, विशिष्टः, पूर्वं न केनापि दृष्टः, न स्मृतः, इदानीं केवलम् अनुभूयते। तस्मात् वाक्यार्थः अत्र विलक्षणः, पदार्थस्मृत्यनन्तरं जायते, वाक्यार्थज्ञानं जायते, स च वाक्यार्थज्ञानमेव शाब्दबोधः। तर्हि इदानीं शब्दः करणं, पदार्थस्मृतिः वृत्त्या पदजन्यपदार्थोपस्थितिः व्यापारः। वाक्यार्थज्ञानं यदस्ति, स्मृतानां पदार्थानां मध्ये विद्यमानस्य अन्वयस्य ज्ञानं यदस्ति, स च शाब्दबोधः इति फलम् इति त्रयम् अस्माभिः निरूपितम्। अनया प्रक्रिया शाब्दबोधः जायते इत्युक्तम्। अधुना प्रश्नः, शब्दः कः इति, शब्दः कः, कः शब्दः, किं ध्वनिशब्दः, ध्वनिः रवः यः जायते सः शब्दः, लोके ध्वनिरेव शब्दः। अत एव लोके शब्दं मा कुरु इत्युक्ते कोऽपि शब्दः न करणीयः, एवं हस्ततालिकयापि शब्दो न करणीयः इत्यर्थः। तस्मात् हस्ततालिकापि शब्दः, यथा च वाहनानां रवः भवति खलु, हार्न् इति संस्कृतेन किं हुङ्कारः, हुङ्कारः यत् क्रियते, सोपि शब्दः, सोपि रवः, तस्य शब्दस्य कोऽपि अर्थो न भवति। परन्तु वर्णात्मकशब्दः कश्चित् भवति, यथा अस्माकं कण्ठेन ये ध्वनयः निष्पाद्यन्ते, तेषां ध्वनीनां समुदायरूपेण ये शब्दाः भवन्ति, ते शब्दाः वर्णात्मकाः भवन्ति। एवञ्च वर्णात्मकशब्दानां समुदायः भवति पदं, पदानां समुदायो भवति वाक्यम्। अत्र शब्दशब्देन न ध्वनिः, न वर्णः, नापि पदम्, अपि तु वाक्यं स्वीक्रियते। शाब्दबोधो नाम वाक्यार्थज्ञानम् इत्यर्थः, न तु पदज्ञानमर्थः। किमर्थम् इत्युक्ते पदज्ञानं पूर्वमेव अस्ति, पदस्य अर्थः कः इति पूर्वमेव जनाः जानन्ति, एवञ्च पदप्रयोगेण जनानाम् आकाङ्क्षा शमनोऽपि न जायते। वस्तुतः जनाः किं श्रोतुमिच्छन्ति, वाक्यान्येव श्रोतुमिच्छन्ति, पदानि श्रोतुं नेच्छन्ति। किमर्थं पदानि श्रोतुं नेच्छन्ति, पदानि पूर्वमेव ज्ञातानि, अर्थाश्च पूर्वमेव ज्ञाताः, किमर्थं, जिज्ञासं किमस्ति। तस्मात् जिज्ञासा शामकतया जिज्ञासायाः स्वजिज्ञासायाः परिहाररूपेण जनाः शब्दमेव श्रोतुमिच्छन्ति इत्युक्ते वाक्यमेव श्रोतुमिच्छन्ति इत्यर्थः, न तु पदम्। अहं केवलं पदानि प्रयुञ्जे, घटः, रामः, गतः, आगतः, किं भवतां शब्दबोधः जायते वा? तस्मात् पदानाम् इदानीं मया यानि वाक्यानि प्रयुज्यन्ते, तेषु वाक्येषु यानि पदानि सन्ति, तानि पदानि विघटय्य, विषकलय्य, यथा कथञ्चित् तानि पदानि यदि प्रयुज्यन्ते, किं शब्दबोधो जायते? न जायते। किमर्थं?
वाक्यं नास्ति तत्र, केवलं पदानि. यथा च मम व्याख्यानस्य समग्रस्य सर्वाण्यपि पदानि यन्त्रे विषकलये संस्थाप्य पट्टिकां कृत्वा तां पट्टिकां यच्छामि, किं शब्दबोधो जायते? लिस्ट् इत्युच्यते खलु, न भवति पदपट्टिकया तावत् शब्दबोधो न जायते. एवञ्च वाक्येन शब्दबोधो जायते, तस्मात् शब्द एव आकाङ्क्षितः, बोधः शब्देनैव जायते, पदेन तावत् बोधो न जायते. पदेन पदार्थस्य स्मरणमात्रं जायते, स्मरणं नाकाङ्क्षितम्. अत्र स्मरणं नाभीष्टं, किमभीष्टम्? अर्थानुभवः अपेक्षितः, नूतनस्य अर्थस्य अवगमनम् अपेक्षितं. तस्मात् वाक्यमेव तत्र अपेक्षितं, बुभुक्षितं भवति, न तु अन्यत्. शब्दो नाम अत्र वाक्यं, साकाङ्क्षं वाक्यं. वाक्यं नाम किं? पदानां अर्थवतां पदानां समुदायः, अर्थवतां पदानाम्. अनर्थकानि पदानि भवन्ति वा? अनर्थकानि पदानि भवन्ति वा? बहु भवद्भिः श्रुतं तत्सर्वम्, आकाङ्क्षा, आसक्तिः, योग्यता, ओ सर्वम् अस्तु, पश्यामि कथयामि. वयमेव लक्षणं रचयामः, रचितं लक्षणं न पठामः, अस्तु वा? इदानीं लक्षणानि वयमेव उत्पादयामः. तत्र किं ज्ञातम् अस्माकं? शब्दः, पदसमुदायः, वाक्यम्. एतावदेव उक्ते किं भवति? यः कोऽपि पदसमुदायः भवितुमर्हति, स च पदसमुदायः वाक्यमिति भवति वा? न भवति. यथा बालाः कानिचित् शब्दानि रटन्ति, इतस्ततः सञ्चरन्तः बालाः कानिचित् शब्दानि, कानिचित् पदानि, श्रुतानि पदानि रटन्ति, तेन वाक्यं भवति वा? तस्मात् केवलं पदसमुदायो वाक्यं न भवति. निरर्थकपदानां कदाचित् बालाः निरर्थकानि पदानि प्रयुञ्जते, तस्मात् निरर्थकपदान् पदसमुदायः अपि वाक्यं न भवति. तस्मात् अर्थवतां पदानां समुदायः, वस्तुतः पदमित्येव अर्थवदित्येव अर्थः, नापेक्षितम् अर्थ अस्तथापि भवतु, अर्थवतां वर्णसमुदायानां समुदायः, अर्थवतां वर्णसमुदायानां समुदायः पदं, पदं तावत् विभक्त्यन्तं वा अर्थवत्त्वं वा स्वीकर्तुं शक्यते. तस्मात् पदं पदानां समुदायः, अर्थवतामेव भवति. तत्र पदानां यथा कथित् समुदायः वाक्यं न भवति इत्यतः साकाङ्क्षाणां पदानाम् अर्थसमुदायः इति वक्तव्यं. पदानि साकाङ्क्षाणि भवेयुः, परस्परम् आकाङ्क्षा भवेत्. परस्परम् आकाङ्क्षा नाम जिज्ञासाशामकत्वं, यथा च परस्परं सम्बन्धः भवेत् तेषां. यथा च अयमस्ति राजा इत्युक्ते कस्य देशस्य इति प्रश्नः. अयोध्यानां राजा, अयमस्ति प्रजा कस्य देशस्य? केरळानां, केरळानाम् इयं प्रजा. एवं देशविशेषस्य बोधकं यत् पदं, तत् आकाङ्क्षां शमयति, तस्मात् तस्य साकाङ्क्षम् इत्यर्थः. एवञ्च परस्पर आकाङ्क्षावतां पदानां समुदायः वाक्यम्. एतदेव वाक्यलक्षणं भवति. किञ्चित् अन्यदपि योज्यते, तत् पश्यामः अनन्तरम्. आसक्तिरपि योज्यते, आसक्तिमतां पदानां समुदायः आसक्त्या भवति. किमर्थमित्युक्ते ह्यः एकं पदं प्रयुक्तम्, अद्य एकं पदं प्रयुक्तं, तयोर्मध्ये सम्बन्धः अस्ति इति अहं कथयामि चेत् भवन्तः किं गृह्णन्ति वा? तस्मात् किं भवेत्? आसक्ति, इदानीं प्रयुक्ते वाक्ये पदयोर्द्वयोर्मध्ये आसन्नता भवेत्, सम्बन्धः सामीप्येन काल विच्छेदमन्तरा उच्चारणम्, अन्तरा कालान्तरालमन्तरा उच्चारणं यद्भवति तदस्ति. योग्यता अपि अपेक्षिता इत्युच्यते, तदनन्तरं पश्यामः. तत्र एकं लक्षणं सूत्रकारेण उक्तम्, साकाङ्क्षं चेद् विभागे स्यात्. अर्थैकत्वादेकं वाक्यं साकाङ्क्षं चेत् विभागे स्यात्,
इति वाक्यलक्षणम्। अर्थैकत्वादेकं वाक्यम्, इदम् एकं वाक्यम् इति कथं निर्णीयते? फुल् स्टाप् अस्ति, अतः एकं वाक्यं नास्ति। तत्र इदानीं फुल् स्टाप् कुत्रापि भवितुमर्हति आङ्ग्लवाक्ये, कुतः डाक्टर् फुल् स्टाप् भवति। तस्मात् फुल् स्टाप् अस्ति इति एकं वाक्यमिति वक्तुं न शक्यते। तत्तु पश्यन्तु कथं जनाः भ्रमं जनयन्ति। अस्माकं शास्त्रेषु एवं कदापि विचारः न कृतः। अर्थैकत्वादेकं वाक्यं, यस्य पदसमुदायस्य एकोऽर्थः भवति स च भवति अर्थः, एकः अर्थः, तद्वा तद्बोधकं भवति एकं वाक्यम्, एकवाक्यता। समग्रं रामायणम् एकवाक्यं, किमर्थम्? एकमर्थं बोधयति। समग्रं भारतम् एकवाक्यं, धर्मरूपमर्थं बोधयति। तस्मात् एकवाक्यत्वमस्ति। एकवाक्यत्वं नाम अर्थैकत्वात्, विशिष्टैकार्थबोधकत्वात्। सर्वापि सर्वोपि वाक्यसमुदायः एकमर्थं बोधयति। कथमेकमर्थं बोधयति? पश्यतु, रामः ग्रामं गच्छति, बालः मधुरं खादति इत्यत्र एकैका क्रिया बोध्यते। क्रिया एव तत्र एकः अर्थः। तादृशक्रियायाम् अन्यकारकाणि योजितानि भवन्ति विशेषणरूपेण। तस्मात् एकः तत्र अर्थः, नानाकारकविशिष्टः एकक्रियारूपः अर्थः एकः बोध्यते इत्यतः एकं वाक्यं तत्। तर्हि समुदायः एकार्थकः भवेत्। यदि तत्र नाना अर्थाः बोधिताश्चेत् एकार्थबोधकत्वाभावे एकं वाक्यं न बोधितम्। अर्थैकत्वादेकं वाक्यं। तदनन्तरम् अन्यपरीक्षापि तत्र सूचिता अस्ति। परीक्षार्थम् एकं विशेषणं शास्त्रकारेण दत्तं, साकाङ्क्षञ्चित् विभागे स्यात्। यदि वाक्यविभजनं क्रियते चेत् तद् अवशिष्टः भागः साकाङ्क्षः भवेत्। एषा परीक्षा। यदि बालः मधुरं खादति इत्यत्र एकं पदं निष्कास्यताम्, अन्यद् अवशिष्टः भागः, विभागे कृते अवशिष्टभागस्य साकाङ्क्षिता भवति। यदि साकाङ्क्षिता भवति चेत् तर्हि सः एकः समुदायः तद्वाक्यम् इत्यर्थः। मधुरमिति निष्कास्यतां, बालः खादति, किं खादति इति आकाङ्क्षा भवति खलु, साकाङ्क्षत्वं भवति खलु। तर्हि विभागे सति साकाङ्क्षता भवति चेत् यद्भवति तत् सः वर्णसमुदायः, सः पदसमुदायः एकं वाक्यं भवति इति शास्त्रकारेण उक्तम्। एवञ्च अर्थैकत्वादेकं वाक्यं साकाङ्क्षं चेत् विभागे स्यात् इति वाक्यस्य लक्षणं निरुक्तं। शब्दो नाम वाक्यम् इति जातं। शब्दो नाम वाक्यम्। एवं शब्दात् जायमानः, वाक्यात् जायमानः अर्थः, वाक्य अर्थबोधः, शब्दबोधः। तर्हि शब्दबोधो नाम वाक्यार्थबोधः। वाक्यार्थबोधस्य करणं किम् इत्युक्ते पदज्ञानं करणम्। किमर्थं पदज्ञानं करणं, वाक्यज्ञानं करणमिति वक्तव्यं खलु? पदज्ञानमिति किमर्थं वक्तव्यं? वाक्येन खलु जायते, वाक्यं खलु तत्र कारणं, वाक्याभावे शब्दबोधः न जायते। तर्हि वाक्यं कारणं चेत् वाक्यज्ञानं कारणम् इत्युक्तं, किमर्थं पदज्ञानम् इत्युक्तं? वाक्यज्ञानं तथैव भवति खलु, अहं वाक्यं सर्वाणि पदानि उच्चारयामि तदानीं वाक्यज्ञानं जातं, तेन शब्दबोधः जायते। हा, वाक्यज्ञानं भवति चेदपि, यदि भवतां वाक्यज्ञानं जातमिति चिन्तितां, यत्र च भवन् अत एव श्लोके श्रुते छन्दोबद्धे पद्ये श्रुते भवतां वाक्यर्थज्ञानं न भवति पदच्छेदाभावे। किमर्थमिति ज्ञातं वा इदानीं? केवलं वाक्य तत्र श्लोकश्रवणेन पद् समग्रस्य वाक्यस्य श्रवणं जातं, तथापि शाब्दबोधो न जातः। किमर्थं शाब्दबोधो न जातः? पदज्ञानं नास्ति। चैनीयदेशीयः कश्चिदागत्य अत्र चैनीभाषया किञ्चित् वदति चेत्, वाक्यं वदति चेत्, वाक्यं तु श्रुतमेव मया, तथापि वाक्यार्थबोधो न जातः। किमर्थं वाक्यार्थबोधो न जातः? पदानां ज्ञानं नास्ति अस्माकं, केवलं वर्णोच्चारणं श्रुतं मया, परन्तु तत्र कियत्पर्यन्तम् एकं पदमिति न जानामि। तस्मात् पदज्ञानाभावे पदार्थस्मरणं न जायते, पदार्थस्मरणाभावे वाक्यार्थज्ञानं न जायते। तस्मात् वाक्यज्ञानं नापेक्षितम्, अपि तु पदज्ञानम् अपेक्षितम्। शास्त्रकाराः अत्यन्तं सूक्ष्मदृष्टयः। पदज्ञानेन पदार्थज्ञानं, पदार्थज्ञानेन वाक्यार्थज्ञानं, वाक्यार्थज्ञानं शाब्दबोधः।
शाब्दबोधः इत्युक्ते शब्दः पदं न स्वीकर्तव्यं, वाक्यमेव स्वीकर्तव्यं. परन्तु करणं किमिति पृष्टे वाक्यमिति न वक्तव्यं, पदं पदज्ञानमिति वक्तव्यं. तस्मात् पदज्ञानेन पदार्थस्मरणं, पदार्थस्मरणानन्तरं वाक्यार्थज्ञानं, वाक्यार्थज्ञानमेव शाब्दबोधः इति एतावत्पर्यन्तं निष्कृष्टः अर्थः. किम् एतावता शाब्दबोधो जायते? वाक्यं श्रुतं, पदज्ञानं जातं, पदार्थस्मरणं जातं, किं शाब्दबोधः जायते? न पर्याप्यते. पर्याप्ताः अंशाः इतोपि नैके तत्र कारणीभूताः अर्थाः सन्ति. के ते इति चेत्, आकाङ्क्षा योग्यतासक्तिः यथा इत्युक्तं तात्पर्यज्ञानमिष्यते इत्यपि उक्तम्. तत्र वाक्यार्थज्ञानाय यथा च पदस्मरणं जातं, पदार्थस्मरणं जातं, पदार्थानां मध्ये सम्बन्धज्ञानार्थम् आकाङ्क्षा अपेक्षिता. आकाङ्क्षाभावे पदार्थानां मध्ये सम्बन्धज्ञानं न भवति, योग्यता अपि अपेक्षिता. कोऽपि द्विचक्रिकायां द्विचक्रिकया आकाशं दयते इति न वक्तुं न शक्नोति. द्विचक्रिकया आकाशं दयते इति तु न शक्यते. किमर्थं? योग्यताभावात्. द्विचक्रिकायाः सामर्थ्यम् आकाशोड्डयनं नास्ति. अतैव कदाचिदहं शास्त्रीयाणि उदाहरणानि न स्वीकरिष्यामि. तत्र तावत्सु उदाहरणेषु वयं तु तत्रैव अन्यदुदाहरणं नास्ति. सो बि क्रियेटिव्. तस्मात् द्विचक्रिकया आकाशम् उड्डयते अत्रापि न सम्भवति. जले निसञ्चति तत् अस्ति एव. तस्मात् योग्यता नास्ति, योग्यता अपि अपेक्षिता. अन्यथा योग्यताभावे अस्माकं मनसि निष्कृष्टः प्रामाणिकशाब्दबोधो न जायते. तत्र आकाङ्क्षा अपि अपेक्षिता, भवन्तः जानन्ति. न केवलं तावत्, तात्पर्यज्ञानमपि अपेक्षते. अन्यथा कदाचित् गृहे श्मशानं गच्छ इति प्रयोगः. किं श्मशानं गच्छ इति? श्मशानं गन्तव्यं? जना तत्र किञ्चित् वृद्धाः कथयन्ति, कार्यं मा कुरु इत्यस्मिन् अर्थे श्मशानं गच्छ इति कथयन्ति. श्मशानं गच्छ इत्यस्य श्मशानकर्मकं गमनमिति कर्तव्यमिति तत्र न गन्तव्यम्, अपि तु अकार्यं मा कुरु इत्यर्थः. एवं वाक्यप्रयोगेण अर्थग्रहणं यथावत् न गृहीतव्यं, तत्र तात्पर्यज्ञानमपि अपेक्षते. अस्य पुरुषस्य अस्मिन् विषये तात्पर्यमस्ति इति गृहीत्वा तात्पर्यविषयीभूते अर्थे वाक्यार्थग्रहणं कर्तव्यं. तस्मात् तात्पर्यज्ञानमपि इष्यते, तदानीम् अयं सम्पन्नः वाक्यार्थः. तत्र अस्माभिः एतावता पदार्थस्य वाक्यार्थस्य च मध्ये भेदः ज्ञातः. तद् ज्ञातः खलु? पदार्थः भिन्नः, वाक्यार्थः भिन्नः. पदार्थस्तु एकैकः अर्थः, वाक्यार्थो नाम तेषां सम्बन्धः. तत्र पुनः अपरमेकं सूक्ष्मं तत्र प्रश्नमत्र पृच्छामि. केचन कथयन्ति शास्त्रकाराः, तत्र पदेभ्यः अर्थाः स्मार्यन्ते, स्मृताः अर्थाः एव मिलित्वा, अर्थाः एव मिलित्वा स्वस्य अन्वयं बोधयन्ति इति एकः पक्षः. किं कुर्वन्ति? ये स्मृताः अर्थाः भवन्ति खलु, घटादयः अर्थाः, ते एव अर्थाः स्वस्य अन्वयं बोधयन्ति आकाङ्क्षाद्वारेण. यथा सेचनस्य च जलस्य च मध्ये सम्बन्धो नास्ति. सेचनं किं कथयति? सेचनं करणं जलं, क्षम्यतां, सेचनं जलं करणम् अपेक्षितं भवति, न तु अग्निः. अग्निना सिञ्चति इति वक्तुं न शक्यते. किमर्थं? सेचनस्य अग्निः करणं न भवति. तस्मात् सेचनरूपः अर्थः स्वयोग्यमर्थं, स्वयोग्ये अर्थे अन्वयं स्वयमेव कथयति सेचनरूपः अर्थः. एवमेव अग्निरूपः अर्थः अग्नेः यत्र यस्मिन् कर्मणि सामर्थ्यं
तादृशानि कार्याणि एव कार्येभ्यः एव सः अन्वयं प्राप्नोति अग्निः, तस्मात् अन्वयम् अन्यत्र न प्राप्नोति, अन्वयं स्वयमेव बोधयति. एषः क्रमः अभिहितान्वयवादः इत्युच्यते. अभिहिताः पदार्थाः, पदार्थाः अभिहिताः, अभिहितेभ्यः पदेन अभिहिताः पदार्थाः, अभिहितेभ्यः पदार्थेभ्यः अन्वयः बोधितः, तस्मात् अन्वयबोधकानि कानि भवन्ति, न पदानि अपि तु पदार्थाः. अभिहितानि अन्व अभिहितान्वयवादः इति वादः. किमर्थम् अयं वादः प्रस्तुतः इत्युक्ते, इदानीं प्रश्नः अस्माकम् आसीत् पदेन पदार्थस्मरणं जातम्, अन्वयः केन प्राप्तः, अन्वयः कुतः आगतः, किं मनसा कल्पितः, बाह्यकारणं वक्तव्यं, किं कारणमिति पृष्टमस्माकम्. अन्वयस्य कारणं किम्, अन्वयबोधने कस्य सामर्थ्यं, पदार्थानामेव अन्वयबोधने सामर्थ्यमिति कश्चित् पक्षः, स च पक्षः अभिहितान्वयवादपक्षः इत्युच्यते. पदार्थाः एव, ये पदार्थाः लोके सन्ति ते पदार्थाः स्वस्य स्वस्य अन्वयः केन भवेत् इति स्वयमेव सूचयन्ति, तस्मात् पदार्थाः एव अन्वयबोधकाः, तस्मात् अन्वयबोधने सामर्थ्यं पदार्थानामेव इत्यतः, अन्वयबोधकत्वं केषाम् आयातं, पदार्थानामस्ति इत्यतः अभिहितान्वयवादः इति. अभिहितेभ्यः पदार्थेभ्यः अन्वयः बोधितः इति वादः अभिहितान्वयवादः. नैयायिकास्तु कथयन्ति अभिहितेषु पदार्थेषु सत्सु, सर्वे पदार्थाः अभिहिताः, तेषां बोधने सति आकाङ्क्षय, तस्मात् अन्वयबोधकत्वं कस्य इत्युक्ते आकाङ्क्षायाः. आकाङ्क्षा नाम नैयायिकानां मते आनुपूर्वी, द अरेञ्ज्मेण्ट् आफ् द वर्ड्स्, या आनुपूर्वी अस्ति दट् इस् वाट् वी काल् सिण्टेक्स्. द सिण्टेक्स् कन्वेस् सम् मीनिङ्ग्, द वर्ड्स् कन्वे सम् मीनिङ्ग् एण्ड् सिण्टेक्स् कन्वेस् सम् अदर् मीनिङ्ग्. द रिलेशन्शिप् बिट्वीन् द रेफरेन्स्, वर्ड्स् नास्ति, रिलेशन्शिप् वर्ड्स् मध्ये न भवन्ति, अर्थानां मध्ये भवन्ति. तस्मात् अर्थानां मध्ये विद्यमानसम्बन्धः केन बोध्यते इत्युक्ते आकाङ्क्षया बोध्यते. आकाङ्क्षा च अनुपूर्वी, अनुपूर्वी नाम अरेञ्ज्मेण्ट् आफ् द वर्ड्स्. क्रमः, पदक्रमः. इदानीं प्रश्नः तृतीयः, यद्येवम् अभिहितेषु सत्सु पदार्थेषु आकाङ्क्षया वा यदि शब्दबोधः जायते अथवा पदार्थेभ्यः एव शब्दबोधः जायते चेत् अयं शब्दबोधः एव न भवति. किमर्थं, शब्देन किमपि न कृतमत्र, यद्वा आकाङ्क्षया कृतम्, अन्वयः केन बोधितः, आकाङ्क्षया बोधितः अथवा पदार्थः, एवञ्च पदार्थाः कारणम् अथवा आकाङ्क्षा च कारणं, शब्दबोधः इति कथं, शब्देन जायमानः बोधः खलु शब्दबोधः. अत एव मया उक्तम्, अस्माकं पश्यन्तु, आदौ मया एतत् प्रतिज्ञातम्, अणुव्यवसाये कथं भासते अस्माकं, शब्देन एवमर्थं प्राप्नोमि, शब्देन अर्थं ज्ञातवान् अयम् अहं शाब्दयामि इति अणुव्यवसायः. यदि शाब्दयामि इत्यनुव्यवसायश्चेत् शब्दः एव तत्र कारणमिति वक्तव्यं, न तु आकाङ्क्षा न वा पदार्थाः. एवञ्च पदार्थाः कारणमिति वदन्ति चेत् तर्हि शाब्दबोधो न भवति, आकाङ्क्षा कारणं चेदपि शाब्दबोधो न भवति. तस्मात् शाब्दबोधस्य शाब्दबोधत्वं स्थापनीयं चेत् शब्द एव कारणमिति वक्तव्यम्. अतः तृतीयः पक्षः आगतः, अन्विताभिधानवादः. पदानि अन्वितानि एव, अन्वितानेव पदार्थान् बोधयन्ति, अन्वयसहितानेव पदार्थान् बोधयन्ति. पदानि, घटः इति पदं घटमात्रं न बोधयति, पटः इति पदं पटमात्रं न बोधयति, जलमिति पदं जलमात्रं न बोधयति, खादति इति पदं वर्तमानकालिकीं खादनक्रियामात्रं न बोधयति, अपि तु इतरेण सह अन्वितमेव अर्थं बोधयति. घटः क्रिया, क्रियान्वितं घटमेव बोधयति, घट इति पदं. क्रियापदं कारकान्वितं क्रियारूपमर्थमेव बोधयति. तस्मात् अन्वयः कुत्र अस्ति इत्युक्ते तेन अर्थेन सह एव अस्ति. एवञ्च अर्थेन सह अन्वयमपि पदशक्त्या एव बोधयन्ति इत्यतः, पदानि पदशक्त्या एव बोधयन्ति इत्यतः पदशक्तिरेव अन्वयमपि बोधयति. तस्मात् पदानामे, पदानां यथा पदार्थबोधने सामर्थ्यं तथा अन्वयबोधनेपि सामर्थ्यं, पदशक्तिः अन्वयेपि पदशक्तिरस्ति इत्यतः शब्देव कारणं जातं, शब्देनैव खलु अन्वयः बोध्यते. तस्मात् अन्वयः शाब्दबोधः, वाक्यार्थः
शाब्दबोधः इदानीम् उपपद्यते इति अन्विताभिधानवादपक्षः. अन्विताभिधानवादपक्षे अस्ति कश्चित् आक्षेपः. यदि शब्दः अन्वितमेव अर्थं बोधयति तर्हि घटं करोति इति वाक्यं स्वीक्रियतं. घटमिति घटमिति उच्चार्यते. घटपदेन किं बोधितं? क्रियाविशिष्टकारकः एव बोधि कारकीभूतं घट घटरूपः अर्थः एव बोधितः. तर्हि क्रियान्वितः घटः बोधितः, तर्हि करोति इति किमर्थम्? यदि करोति इत्यनेनैव कारकविशेषविशिष्ट घटरूपार्थविशिष्ट कृतिरूपक्रिया एव बोधिता चेत् तर्हि घटमिति किमर्थम्? एकेनैव पदेन अन्वयसहितः अर्थः बोधितश्चेत् पदान्तरस्य किं कृत्यम्? तस्मात् सर्वं पुनरुक्तं स्यात्. यदि एकेन पदेन सर्वोपि अर्थः बोधितश्चेत्, वाक्येन बोधनीयः सर्वोप्यर्थः तेनैव बोधितश्चेत् तर्हि अपरस्य पदस्य किं कृत्यं, किं प्रयोजनं? तस्मात् पुनरुक्तिः स्यात् इति अन्विताभिधानवादे कश्चित् आक्षेपः. कदाचित् कश्चित् ब्रूते वाक्ये पदद्वयमेव न भवति, पदानि बहूनि भवन्ति, परन्तु तेषां पदानां सान्निध्याभावे एतस्य पदस्य सर्वेषाम् अर्थानां सम्बद्धम् अर्थं बोधयितुं सामर्थ्यं न भवति, तस्मात् सर्वाणि पदानि अपेक्षन्ते इति मध्ये केनचिदुक्तं. तत्रापि यदि अन्वयविशेषः कस्यापि एषः अनुभवसिद्धो विषयो नास्ति, घटमिति उक्ते क्रियाविशेषान्वितः घटः बोधितः इति कस्यापि अनुभवो नास्ति घटमित्युक्ते. एवं रामः इत्युक्ते रामः वरं गच्छति इति सर्वोप्यर्थः बोधितः इति केनापि कस्यापि अनुभवो नास्ति. तस्मात् पदेन पदार्थमात्रं बोध्यते इत्येव सर्वेषाम् अनुभवः. सर्वथा अन्वयसहितः अर्थः बोधितः इति कस्यापि अनुभवः नास्ति. तस्मात् एवं न वक्तव्यम् इति न्यायिकानां तत्र महान् आक्षेपः. तत्र एवं वादप्रतिवादचर्चा तु भवति. अनुभवसिद्धः कः विषयः इत्युक्ते, पश्यत घट इत्युक्ते कारकाकाङ्क्षा जायते. घटम् इति वक्तव्यं, घटमित्युक्ते क्रियाकाङ्क्षा जायते. ओ का क्रिया? जानामि. जानामि इत्युक्ते कः? कर्तराकाङ्क्षा कः? जानामि इत्युक्ते अहमेव इत्येव तत्र सिद्धमिति जानाति. जानाति इत्युक्ते कः इति आकाङ्क्षा. एवञ्च तत्र सर्वत्रापि एतत् लक्षणीयम् अस्माभिः, पदानि केवलम् अर्थमात्रं न बोधयन्ति अपि तु सामान्यतः इतरान्वितम् अर्थं बोधयन्ति. सामान्यतः इतरान्वितम् अर्थं किञ्चित् बोधयन्ति. सामान्यतः इतरान्विते अर्थे बोधिते सति सः अन्वयः ईषदन्वयः बोधितः इति अपरः अर्थः कः, तेन अन्वितः अपरः अर्थः कः इति जिज्ञासा जायते. तदानीं तस्य अर्थस्य बोधने सति ताभ्याम् अर्थाभ्यां तयोः ताभ्यां पदाभ्यां मिलित्वा अन्वयविशेषः ज्ञायते. अन्वयविशेषस्य ज्ञानं, तस्मात् अन्वयविशेषज्ञानं पदार्थयोः द्वयोः ज्ञाने सत्येव जायते. सामान्यतः अन्वयज्ञानं पदमात्रेणापि जायते. एवञ्च पदमात्रेण न केवलं पदार्थज्ञानम् अपि तु सामान्यतः इतरान्वितः पदार्थः ज्ञायते. पदान्तरसान्निध्यवशात् समग्रोपि विशेषः अन्वयः यः अस्ति, इदं कारकम्, इदं कर्तृत्वम् इत्यादि समग्रोपि अन्वयविशेषः पदान्तरसान्निध्यात् जायते. तस्मात् एकैकं पदमपि सार्थकं, वाक्यमपि सार्थकं, पदे पदशक्त्या एव अन्वयः बोध्यते. तस्मात् अयं शाब्दबोध एव इति तृतीयः पक्षः अपि अत्र प्रतिपादितः. एवं मीमांसकानां पक्षद्वयं, नैयायिकानाम् एकः पक्षः, नव्यमीमांसकानां तृतीयः पक्षः इत्येवं सर्वे पक्षाः शाब्दबोधे विषये एते विषयाः भवन्ति. इतोपि सूक्ष्मतराः विषयाः शास्त्रकारैः प्रतिपादिताः. शाब्दबोधम् एकं तत्त्वमेव आश्रित्य प्रायशः 2000 पुटात्मकः ग्रन्थः रचितः. शाब्दबोधमीमांसा इति
आचार्य रामानुज तथाचार्यैः कश्चित् ग्रन्थः इदमिदानीं रचितः गतदशके इट्स् वेरि लेटेस्ट् तस्य ग्रन्थस्य फ्रेञ्च् देशेन महान् पुरस्कारः दत्तः पद्मभूषण तेषां न स्मरामि नाम तेषां देशस्य अत्यन्तं अत्युन्नता प्रशस्तिः तत्र दत्ता एवञ्च अस्माकं देशस्य महती सम्पत्तिः शाब्दबोधे विषये वर्तते सहस्रशः पृष्ठानि लिखितानि इदानीं लभ्यन्ते अलिखितानि